शुभसन्ध्या सर्वेभ्यः सर्वाभ्यश्च नमो नमः। सौन्दर्यलहर्याः श्लोकः द्वात्रिंशत्यः श्लोकः। शिवशक्तिः कामक्षितिरतरविशीत किरणः स्मरोहंसशक्रस्तदनुच परामारहरयः अमीरुल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम्। भो मातः ऋङ्कारयुक्ताः शिवशक्ति काम क्षितिरूपात्मकाः क ए ई लकाराः अपि च रविचन्द्र स्मर हंस शक्ररूपात्मकाः ह स क ह लकाराः अनन्तरं परामार हरिरूपात्मकाः सकलकाराः भवत्याः नामरूपात्मकाः अङ्गाः एव वर्तन्ते। क ए ईल ह्रीं हसकहल ह्रीं सकल ह्रीं इति पञ्चादशी मन्त्राङ्गयुक्ता देवी त्वमेव असि इति।